अस्यां संस्कृत ईपीजी पाठशालायां भवतां स्वागतम्। अहमस्मि सुदर्शनन् सुन्दरराजः। नवदेहलीस्थ श्री लाल बहदूर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य मानितविश्वविद्यालयस्य दर्शनसंकायान्तर्गत विशिष्टाद्वैत वेदान्त विभागस्य सहायकाचार्यः। अद्य वयं पाठशालायां बौद्धदर्शनमधिकृत्य अध्ययनं कुर्मः। गते पाठेपि अस्माभिः बौद्धदर्शनस्य विषये अध्ययनं कृतमासीत्। तत्र बुद्धस्य परिचयः, बौद्धसाहित्यिकग्रन्थानां विषये परिचयः, एवं तावत् चत्वारि आर्यसत्यानि, त्रिरत्नानि इति विषये अस्माभिः अध्ययनं कृतमासीत्। अद्य तावत् वयं बौद्धदर्शने बौद्धानां यः सिद्धान्तः भवति, कर्मसिद्धान्तः, क्षणिकत्ववादसिद्धान्तः, एवं प्रतीतिसमुत्पादः, एवं बौद्धानां ये तावत् तत्र भेदाः सन्ति, वैभाषिक श्रोत्रान्तिक माध्यमिकादि ये भेदाः सन्ति तेषां विषये, एवं तत्रापि केषां तावत् हीनयान नाम्ना व्यवहारः, केषांच महायान नाम्ना व्यवहारः इत्येवमादिविषये अध्ययनं करिष्यामः। प्रथमं तावत् अस्माभिः इदं ज्ञातव्यं भवति यत् महात्मना बुद्धेन बहवः उपदेशाः लोककल्याणाय प्रसारिताः सन्ति। बहवः भिक्षवः गौतमबुद्धस्य उपदेशान् आत्मसात् कृत्य तान् दुःखसंस्तरणाय बहून् प्रति उपदिशन्ति स्म। अध्येतृभिक्षूणां बहुसंख्याकत्वेपि केचन तत्त्वसाक्षात्कारमात्रतृप्ताः, लोकेभ्यो विमुक्ताः, केचन च बुद्धोपदेशसंरक्षणाय ग्रन्थान् प्रणीतवन्तश्च, केचन च तदाधारेण उपदेशान् अकुर्वन्। प्रायः गौतमबुद्धस्य सर्वेपि उपदेशाः साक्षात् सम्प्राप्तानां दुःखानां नाशमार्गम् अभिवदन्तः भवचक्रतरणाय सर्वान् प्रेरयन्ति। बोद्धप्रतिपत्ति अनुगुणम् उपदेशानां स्तरः अपि अवश्यमेव नौन्यम् आधिक्यं च स्थितिम् आवहति। तत्र विषयवस्तु धरति। उपदेशेषु केचन दार्शनिकतत्त्वानि अपि अन्तर्निहितानि सन्ति। तानि स्थौल्येन चातुर्विध्यं भजन्ते। यथा प्रतीत्यसमुत्पादः, कर्म, क्षणिकत्ववादः, अनात्मवादश्चेति। तत्र प्रतीत्यसमुत्पादः नाम कः? गते पाठेपि अस्माभिः ईषत् प्रतीत्यसमुत्पादविषये अध्ययनं कृतमासीत्। अयं बौद्धविचारः प्रायः सर्वेषु दर्शनेषु विचारितप्रकारेण तु अवगमने तावत् सरलः एव भवति। तत्र कार्यकारणविषये काचन शाश्वती नियति लोके दृष्टिगोचरा वर्तते। कारणमन्तरा कार्यस्य अनुत्पत्तिरेव सा नियति। तां नियतिं स्वरूपयत्ययं प्रतीत्यसमुत्पादः। कार्यस्य उत्पत्तिविषये बहवः वादाः दर्शनेषु उपलभ्यन्ते। वादाश्च शाश्वत उच्छेदवादादि भेदेन वर्गीकृताः अनेकैः दार्शनिकैः। तथा च लौकिकपदार्थानां सम्यक् परिशीलने च केचन नित्याः अनादिमन्तश्च अनुभूयन्ते। एवं च कतिपयवस्तूनां शाश्वतत्वकथनेनैव तेषाम् अकारणकत्वं, वस्त्वन्तर अनाश्रितत्वं च स्वतः स्पष्टमिति शाश्वतवादस्य सारः। वस्तुनः नाशे च तस्य न कश्चिदपि अवशेषः तिष्ठति इति उच्छेदवादस्य सारः। बुद्धस्तु कार्यकारणविषयोः अनयोः अस्पर्शनेन अन्यमेव मार्गं मध्यस्थं प्रकाशयति। अयमर्थः तावत् सुत्तनिकायग्रन्थादिषु सुस्पष्टः भवति। सः मार्गः एव प्रतीत्यसमुत्पादः इति कथ्यते। अयं प्रतीत्यसमुत्पाद एव बुद्धस्य कार्यकारणविषये परमसिद्धान्तः भवति। प्रतीत्यसमुत्पादस्य अयं विशेषः यदयं नियतिवादं स्वभाववादमपि न अनुमोदते। वस्तूनि सर्वाणि अपि न तु नित्यानीति बुद्धस्य अभिमतिः। एवं शाश्वतवादस्य स्वतः अयं प्रतीत्यसमुत्पादः प्रत्याख्यानं करोति। सर्वाणि वस्तूनि वस्त्वन्तरेभ्यः एव जायन्ते, तेषां नश्यत्वव्यवहारेपि न पूर्णं नश्यन्ति। वस्त्वन्तरस्वरूपेण तेषाम् अंशः अवश्यमेव तिष्ठत्येव। अनेन उच्छेदवादस्य खण्डनमपि सुव्यक्तमेव भवति। वस्तुनः शाश्वत उच्छेदवादौ ऐकान्तिकौ इत्यतः एतयोः अनादरः बुद्धेन कृतः इति वक्तुं शक्यते। आर्यसत्यानाम् उपदेशक्रमे
द्वितीयमार्यसत्यं दुःखसमुदयः इति अस्माभिः पूर्वपाठे अधीतः। तत्र दुःखसमुदयः नाम दुःखकारणमिति। अत्रैव प्रतीत्यसमुत्पादस्य विषयः दार्शनिकैः परिलक्ष्यते। प्रतीत्यसमुत्पादस्य विषये पूर्वपाठे एव ज्ञातव्यांशः मया प्रकटीकृतः, अतः अत्र अधिकः विस्तारः मया न कृतः। इदानीं कर्मसिद्धान्तविषये पश्यामः। कर्मसिद्धान्तस्तावत् दर्शनेषु प्रतिपदम् अस्माभिः द्रष्टुं शक्यते। लौकिक अलौकिकभेदेन बहुधास्य विचारः सामान्यजनमानसेपि अंकुरितः, परिस्थित्यनुगुणं बहुधा स्तूयते, जनैः शप्यते च। अन्यथागत्या सर्वेपि कर्मसिद्धान्तं यथा कथञ्चित् स्वरूपयित्वा समर्थयन्ति इति समाना धृतिः एव लोके वर्तते। बुद्धोपदेशसारस्तु अत्र तावत् सर्वोऽपि जन्तुः स्वकृतकर्मानुसारं फलभाक् भवति। कर्मफलमेव सर्वस्यापि जन्तोः जन्मादि निर्धारकं भवति। वर्तमानजीवनमपि गतजन्मसु आचरितकर्मणां परिणतिरेव। भाविजन्मनश्च स्वरूपं प्रकृतकर्मनिष्ठमेव भवति। भाग्यमपि कर्माधीनमेव भवति। बुद्धानुसारेण तु जीव एव स्वकर्मणः अधिपतिः भवति। जीवस्य कर्म एव आधारः, जीवसन्ततिश्च कर्म एव, जीवत्वस्थितिरपि स्वकर्मसापेक्षम् इत्यादिकम् अन्यत्र दर्शनेषु अनुक्तम् अत्रत्यं कर्मसिद्धान्तप्राशस्त्यम् अभिव्यञ्जयति। कर्मसिद्धान्तस्य विस्तरशः अर्थग्रहणं मध्यमनिकायग्रन्थादिषु सुलभं भवति। इदानीं क्षणिकत्ववादविषये पश्यामः। गौतमबुद्धस्य क्षणिकत्ववादः विशेषतः दर्शनस्यास्य स्वरूपं स्पष्टयति। जागतिकसर्वपदार्थानां क्षणमात्रावस्थायित्वं, तदवधि उत्तरे क्षणे तेषां नश्यत्वप्रकाशनं क्षणिकत्ववादस्य सारः। तथा च यन्नित्यं जगति वीक्ष्यते तदपि अनित्यमेव, यच्च महत्वादियुक्तं भवति तदपि अधोगतिं प्राप्नोति, यत्र जन्म तत्र मृत्युः इत्येवं क्रमेण क्षणिकत्ववादस्य प्रतिपाद्यशाखाभेदप्रभेदाः अनेके भवन्ति। केचन सर्वस्यापि वस्तुनः परिवर्तनशीलत्वं प्रकाशयन्तः प्रत्येकं पक्षद्वये क्रोडीकुर्वन्ति। प्रत्येकं सदित्येकः पक्षः, प्रत्येकम् असदित्यपरः पक्षः। बुद्धदृष्ट्या तु वस्तुनः सदसत्पक्षत्वकल्पनं तावत् अतिवादमात्रमेव। अतएव अतिवादम् इदम् अनादरन् प्रत्येकं वस्तु न सत् नासत् इति वादं समर्थयन् बुद्धः परिवर्तनशीलस्वभावख्यापकं वादं समर्थयति। परिवर्तनमेव सर्वसत्तायाः अपि स्वभावं, नैरन्तर्येण परिवर्तनमेव सर्ववस्तुनः सत्यपदम् इति वक्तुं शक्यते। किन्तु परिवर्तनस्य रूपणं तावत् कारणनियमाधीनं भवति। वस्तुतः अनित्यवादसमयैव बुद्धः अमुम् अर्थजातं प्रकाशयति। तदाश्रितैस्तु तमेव अर्थम् अन्तर्वहन्तं क्षणभङ्गुरत्वस्यापि बोधकं शब्दान्तरं क्षणिकत्ववादनामकं वदन्ति। सर्वस्य वस्तुनः अपि जन्म प्रत्ययाधीनं, प्रत्येकं दृष्टौ च क्षणिकत्वं च भवति। क्षणविशेषे परिलक्षितं वस्तु उत्तरे क्षणे तदुत्तरे क्षणे एव विपरिणमते, सक्रमः अनुवर्तते च। इदानीम् अनात्मवादविषये अध्ययनं कुर्मः। परिदृश्यमानस्य जगतः स्वभावस्तु अनित्यत्ववादे अर्थात् क्षणिकत्ववादे प्रपञ्चितः। जगतः स्वरूपं किम् इति विचारे कृते दार्शनिकेषु बहुधाः प्रतिपत्तयः स्फुरन्ति। केचन जगज्जडमिति वदन्ति, केचन जगदात्मेति कथन्ति। बुद्धस्तु संसारम् अनित्यमेव समर्थयति। तथा च संसारः क्षणिकः, यः क्षणिकः सः अनित्यः, यः अनित्यः स दुःखवेशितः। दुःखवेशितत्ववादस्य संसारस्य आत्मत्वं न स्यादेव, अर्थात् आत्मा न संसारः, तस्मादेव अन्यः। परिवर्तनशीलवत् अनित्यः त्वन्यत् न नित्यं किञ्चित् स्यादेव। आत्मनः नित्यत्व अनित्यत्व विषय विचारेषु बुद्धः मौनमेव आतिष्ठते। प्रायः आत्मनः अस्तित्वकथने औपनिषदशाश्वतवादानां सह सहमतिः बुद्धस्य मिलिन्दप्रश्नग्रन्थेऽपि बुद्ध अभिमत आत्मनः स्वरूपविषये जिज्ञासाशमनम् आनुभविकमेव वर्तते।
तत्र हि राज्ञा मिलिन्देन आचार्यनागसेन आत्मस्वरूपविषये जिज्ञासितः। तत्र हि राज्ञा मिलिन्देन आचार्यनागसेनः आत्मविषये जिज्ञासितः। उत्तरत्वेन पञ्चस्कन्धस्कन्धितत्वम् आत्मनः प्रकाशितं। रूप संज्ञा वेदन संस्कार विज्ञानानि पञ्चस्कन्धाः। यथा लोके अश्वचक्रादिसङ्घातविशेषेषु रथादिव्यवहारः तथैव पञ्चस्कन्धसङ्घाते आत्मव्यवहार इति बुद्धपदगामी आचार्यनागसेनः। यावत् पञ्चस्कन्धानां स्थितिः तावद् आत्मसत्त्वं पञ्चस्कन्धसङ्घातेभ्यः भिन्नः न आत्मा इति वक्तुं शक्यते। रूपस्कन्धे वर्ण आकारादयः समाविष्टाः सन्ति। वस्तुनः नामजात्यादिविहीनानाम् अनुभूतिः रूपस्कन्धाधीना भवति। संज्ञा च क्रमे द्वितीया भवति। नामजात्यादिविशिष्टप्रतीतिकरी भवति। तृतीयायां वेदनायां सुख दुःख भय शोकादीनाम् अनुभूतिः जायते। तुरीये तावत् संस्कारे वस्तुनः हेयोपादेयतादित्वानाम् अनुभवः साहाय्यते। पञ्चमस्तु विज्ञानं चित्तचेतनादिशब्दवाच्यं भवति। एतत् पञ्चस्कन्धयोगः आत्मा। इदानीं बौद्धसम्प्रदायविषये पश्यामः। बुद्धेन तावत् धर्मचक्रं प्रवर्तितम्। अस्तङ्गते सूर्ये अन्धकारप्रवेशवत् बुद्धस्य निर्वाणे प्राप्ते 2 शताब्दिककालानन्तरे एव बुद्ध अनुयायिषु बुद्धोक्तविषयेषेव मतभेदः, ततः कलहः, ततः वैरिरिति क्रमेण असह्यस्थितिः अभवत्। अथापि तेन बौद्ध अभिमानम् अत्यजन्। बोधृभेदेन अवगतिविषयस्य नानाप्रकारत्वदर्शनेन अन्ततः कश्चन मार्गः अनुसर्तव्यः इत्यतः अनन्तरकालिकबौद्धाः प्राधान्येन मार्गद्वयम् अनुसरणयुक्तम् अकुर्वन्। बौद्धानां मार्गः यानसंज्ञया व्यवह्रियते। एके स्थविरवादिनः अर्थात् परम्परावादिनः, अपरे महासाङ्घिकाः सुधारवादिनः इति वक्तुं शक्यते। परस्परं विरोधम् आपद्यमानौ इमौ हीनयानमहायानसंज्ञाभ्यां व्यवहारभाजौ अभवताम्। हीनयानमहायानानां स्वरूपविषये पश्यामः। सम्यक् सङ्कल्पादिना अष्टाङ्गमार्गेण अर्हत्वस्थितिप्राप्तिरेव हीनयानानुयायिनां हृद्भावः इति वक्तुं शक्यते। किन्त्वयं विशेषः प्रयत्नसाध्यरूपः भवति। एवम् इयं तावत् बुद्धत्वस्थितिस्वरूपापि भवति। इयं तावत् सर्वस्यापि सुलभा न भवति। सम्बोधिसत्त्वस्य आप्तिरेव महायान अनुयायिनाम् उद्देश्यं स्यात्। ते हि बुद्धत्वं प्रतिव्यक्तौ अनभिव्यक्तं तिष्ठत् इति समर्थयन्ति। बुद्धत्वस्य प्रकाशः समयानुसारेण भवति। करुणा श्रद्धा प्रेमादिभिः बोधिसत्वावस्था सर्वैरपि आत्मसात् कर्तुं शक्यते। हीनयान अनुयायिनां तु सम्बोधिसत्वस्य कठिनसाध्यत्वात् तदप्राप्तवतां पुनर्जन्म इति वदन्ति। अविद्यामूलककर्मफलानाम् अवश्यम् अनुभाव्यत्वात् स्वर्गनरकादीनामपि स्वीकारः हीनयानानाम् अभिप्रेतः वर्तते। तेषां दृष्टौ तावत् बुद्धः अलौकिकपुरुष एव। अर्हस्थिति अवाप्तिरेव हीनयानानां परमा स्थितिः। महायान अनुयायिनस्तु अर्हत्वस्थितिमात्रं निर्वाणस्वरूपं नानुमन्वते। अर्हत्बोधिसत्वयोः अयं भेदः यत् स्वस्यैव दुःखस्य अपसरणेन अर्हत् निर्वाणं कामयते। बोधिसत्वं तु प्राणिमात्रेषु दयां वर्धयन् तत्तद्दुःखानाम् अपसरणरूपं भवति। अर्हत्वमात्रस्यैव निर्वाणस्वीकरणं स्वरूपदृष्ट्यैव आरसिकम् इत्यतः बोधिसत्वप्राप्तिरेव निर्वाणप्रापिका तत्र प्रतिष्ठाप्य। प्रत्येकं यानस्य 2 दार्शनिकसम्प्रदायौ विकासं गतौ। वैभाषिकश्रौत्रान्तिकौ दार्शनिकमते हीनयानमहायानस्य अनुकारकौ। तत्र वैभाषिकश्रौत्रान्तिकौ दार्शनिकमते हीनयानमार्गस्य अनुसारिणौ भवतः। योगाचारमाध्यमिकौ महायानस्य समर्थकौ भवतः। एतेषां मतानां स्वरूपगर्भमयं श्लोकः हस्तामलकवत् अवगमयति। मुख्यो माध्यमिको विवर्तमखिलं शून्यं मेने जगत्
योगाचारमते तु सन्ति मतयः तासां विवर्तोऽखिलः अर्थोऽस्ति क्षणिकत्वसौ अनुमितो बुद्ध्येति सौत्रान्तिकः प्रत्यक्षं क्षणभङ्गुरं च सकलं वैभाषिको भाषते। तत्र वैभाषिकमतस्य विषये पश्यामः। तत्र आदौ सर्वास्तित्ववादीति नाम्ना व्यवहर्यमानं मतमेव वैभाषिकनाम्नापि व्यवहारभाक् अभवत्। अतः दर्शनान्तरेषु बहुस्तरेषु बौद्धखण्डनसन्दर्भेषु वैभाषिकं सर्वास्तित्ववादिनम् इत्येव तद्दर्शनाचार्याः सम्बोधयन्ति। तत्र वैभाषिकमतं सप्तभिः प्रमुखग्रन्थैः शास्त्रितं विद्वद्भिः अर्थात् तज्ञैः एवं तावत् शास्त्रितं वर्तते। आदौ तावत् कात्यायनीपुत्रस्य ज्ञानप्रस्थानशास्त्रम् इति ग्रन्थः सर्वास्तित्वमतस्य समर्थनफलस्य प्रकाशः। अयं ग्रन्थः संस्कृतभाषया भाषितः। ग्रन्थनिर्माणकालस्तु बुद्धनिर्वाणकालात् 300 वर्षसमनन्तर इति तत्र अध्ययनेन ज्ञायते। विभाषायाः प्रामाण्यप्राबल्यस्वीकरणे न इदं वैभाषिकमिति व्यवहृतं। वसुबन्धुस्तु वैभाषिकशब्दम् एवं समर्थयति, विभाषया दीव्यन्ति चरन्ति वा वैभाषिकाः। तत्र वैभाषिकमतं यद्भवति तद्विषये पश्यामः। सर्व अस्तित्वसमर्थकं मतं वैभाषिकं भवति। वैभाषिकमते सर्वे पदार्थाः द्विविधाः विभक्ताः। विषयगताः पदार्थाः विषयगताश्चेति विभागः। तत्र विषयगताः स्कन्ध आयतन धातुभेदेन त्रिविधाः। तत्र स्कन्धः रूपवेदन संज्ञा संस्कार विज्ञानानि इति 5। वस्तुज्ञानसाधकम् आयतनं षड्विधं भवति। अतएव षडायतनम् इति अपि व्यवहारः। तत्र आयतनं षट्: चक्षुः, रसना, घ्राण, त्वक्, श्रोत्र, मनांसि इन्द्रियाण्येव आयतनं, षडायतनं। तेषां क्रमशः रूप, रस, गन्ध, स्पर्श, शब्द धर्माः विषयाः भवन्ति। इन्द्रिय तद्विषयोः आहत्य ग्रहणे तु 12 आयतनानि भवन्ति। ज्ञानप्रवाह उत्पादक सूक्ष्मतत्त्वानि धातुसंहितानि भवन्ति। षडिन्द्रियाणि तेषां विषयाः 6, तेषां च विज्ञानविशेषाः 6 इति आहत्य 18 धातुसंहितानि सन्ति। विषयगतास्तु संस्कृतधर्म असंस्कृतधर्ममुखेन द्विधा विभज्यते। हेतुप्रत्ययाभ्याम् उत्पन्नः धर्मः संस्कृतधर्मः भवति। अस्थिर अनित्य आश्रवयुताः असंस्कृतधर्माः भवन्ति। आश्रवः मल अपरपर्यायः भवति। एवं तावत् रूप, चित्त, चैतिक, चित्तविप्रयुक्तेति 4 भेदाः संस्कृतधर्मस्य सन्ति। तत्रापि रूपस्य धर्मस्य 11, चित्तधर्मस्य 1, चैतसिकधर्मस्य 40, चित्तविप्रयुक्तधर्मस्य 14 इति अवान्तरभेदाः सन्ति। स्थिरनित्यविशुद्धाः हेय प्रत्ययाभ्याम् अनुत्पन्नाश्च धर्माः असंस्कृतधर्माः इति कथ्यन्ते। आकाश प्रतिसंख्यानिरोधभेदेन असंस्कृतधर्मः 3विधः। तत्र आवरणरहितः अनावरणकश्च आकाशः भवति। आकाशश्च नित्यानित्यविभ्वादिस्वरूपः भवति। येन प्रज्ञानेन रागद्वेषादिशास्त्रवधर्माणां निरोधः भवति सः प्रतिसंख्यानिरोध इति कथ्यते। येन प्रज्ञातेन अर्थात् स्वभावेनैव रागद्वेषादि शास्त्रवधर्माणां निरोधः भवति स अप्रतिसंख्यानिरोधः इति कथ्यते। इदानीं सौत्रान्तिकमतस्य विषये अध्ययनं कुर्मः। विभाषायाः टीकायाः प्राबल्येन प्रामाणिकत्वस्वीकारात् यथा तद्धीमात्रवतां तावत् वैभाषिकत्वसंज्ञा तथैव सुत्तपिटकमात्रग्रन्थस्य प्राबल्येन प्रामाणिकत्वस्वीकारात् सूत्रान्तरहस्यज्ञानवतः अस्य सौत्रान्तिकत्वसंज्ञा अभवत्। ये सूत्रप्रामाणिकाः न तु शास्त्रप्रामाणिकाः ते सौत्रान्तिकाः इति वक्तुं शक्यते। कुमारलातं सौत्रान्तिकमतस्यास्य प्रतिष्ठापकं ह्येन्चायाङ्ग् प्रभृतयः आमनन्ति। ह्येन्चायाङ्ग् कल्पनामण्डितिकानां बहवः सौत्रान्तिकमतस्य प्रचारकाः प्रसारकाश्च अभवन्। ते धर्मलात, बुद्धदेव, यशोमित्र प्रभृतयः भवन्ति। विभाषादिग्रन्थानां विरचनं व्यक्तिविशेषेण कृतम् इत्यतस्तु
तेषु दोषाः स्वाभाविकाः इत्यतः सौत्रान्तिकाः तान् न आद्रियन्ते। इदानीं सौत्रान्तिकस्य सिद्धान्तं पश्यामः। बाह्य अस्तित्व अनुमेयवादिनः सौत्रान्तिकाः भवन्ति। अस्तित्वञ्च बाह्यपदार्थवत् चित्तस्यापि परिलक्षितम्। सौत्रान्तिकास्तु विज्ञानवादिनां विज्ञानमात्र अस्तित्वप्रतिपादनं तस्यैव भ्रान्त्या बाह्यवस्तुत्वेन दर्शनम् इत्यादिकं सिद्धान्तजातं खण्डयन्ति। पदार्थानां सादृश्यसम्भवं पदार्थभेदसत्त्वनिष्ठं। पदार्थस्य एकत्वे मात्रे स्वीकृते सादृश्यं कस्यापि वक्तुं न शक्यते। अतः बाह्यवस्तुनः पृथक्सत्त्वमस्ति इति सूत्रान्तरहस्यवेदिनः सौत्रान्तिकाः। इदानीं सौत्रान्तिकवैभाषिकयोः अन्तरं किं पश्यामः। हीनयानस्य सौत्रान्तिकवैभाषिकमते अनुयायिनौ उभौ अपि बाह्यवस्तुनः सत्तां समर्थयन्ति, किन्तु बाह्यवस्तुप्रत्यक्षविषये तावत् विवदन्ते। वैभाषिकास्तु बाह्यपदार्थानाम् अव्यवहितं प्रत्यक्षं स्वीकुर्वन्ति। सांसारिकसकलपदार्थानां क्षणभङ्गुरत्व अवगमात् तेषां प्रत्यक्षसमसम्भवम् इत्यतः पदार्थज्ञानम् अनुमेय अवसेयम् इति वदन्ति। यतोहि प्रत्यक्षस्य इन्द्रियार्थसन्निकर्षजन्यत्वात् द्वितीयक्षण एव इन्द्रियार्थसन्निकर्षसम्भवात् तदानीं प्रथमक्षणवर्ती वस्तुनः नाशादेव अप्रत्यक्षम्। द्वितीयक्षणवर्ती संस्कारबलेन प्रथमक्षणवर्ती वस्तुनः ज्ञानम् आनुमानिकं भवति। तेन अनुमानेनैव प्रथमक्षणवर्ती वस्तुनः सत्तापि निश्चीयते। वैभाषिकानाम् अभिमतिस्तु अनुमानस्य व्याप्तिज्ञानाधीनत्वमेव। तत्र व्याप्तिज्ञानस्य च प्रत्यक्षाधीनत्वात् प्रत्यक्षमन्तरा नानुमानं प्रवर्तते। सौत्रान्तिभिः बाह्यवस्तुजातं व्यवहितं भवति इति निश्चयात् अनुमानशरणागतिः तैः कृता वर्तते। बाह्यवस्तुनः ज्ञानस्य प्राप्यमानत्वात् तत्करणस्य अवश्यम् अभिव्यञ्जनीयत्वाच्च। इदानीं सौत्रान्तिकमते ज्ञानस्य उत्पत्तिः कथं भवति इति पश्यामः। आलम्बन समनन्तर अधिपति सहकारी इति चतस्रः ज्ञानोत्पत्ति आधारावस्थाः सौत्रान्तिकैः मन्यते। पटादिबाह्यवस्तुज्ञाने आलम्बनं कारणं भवति, तस्य ज्ञानाकृतिबोधकरत्वात्। अनन्तरम् उत्तरकालिकम् आकृतिग्रहणशक्तिप्रदति पूर्वकालिकं ज्ञानं कारयति। इन्द्रियम् अत्र अधिपतिः भवति। इन्द्रियमन्तरा बाह्यज्ञानस्य सम्भवात् इन्द्रियाणां बाह्यज्ञाननियामकत्वाच्च ज्ञानस्य प्रकाशः सहकारी भवति। एवं प्रकारेण ज्ञानोत्पत्तिहेतवः आलम्बनादयः सन्ति। आणविकसिद्धान्ते तु उभयोः दर्शनयोः ईषदिव भेदः परिलक्ष्यते। परमाणु आकाशम् उभयमपि भावपदार्थ एवेति। अथापि सौत्रान्तिकाः परमाण्वोः स्पर्शभावं नानुमोदते। तत्कारणं तु सावयववस्तोः एव स्पर्शसम्भवम् इति ते नियमं स्वीकुर्वन्ति। परमाणु आकाशयोः निरवयत्वात् तयोः स्पर्शः अनुपपद्यते इति भावः अस्माभिः प्राप्तुं शक्यते। वस्तुतः सत्ताविषये उभयोः भेदः विद्यते। सौत्रान्तिकास्तु पदार्थस्य वस्तुनः वर्तमानकालिकीं सत्तामेव स्वीकुर्वन्ति। तदर्थमात्रविरुद्धाः वैभाषिकास्तु तस्यैव पदार्थस्य भूतवर्तमानभविष्यादि सर्वकालेष्वपि सत्तां स्वीकुर्वन्ति। क्षणभङ्गुरत्वेन पदार्थेन सत्तायाः अपि नष्टत्वात् कालान्तरेषु पदार्थसत्ता स्वीकरणप्रयासः व्यर्थ एवेति तत्र सौत्रान्तिकाः मन्यन्ते। इदानीं प्रमाणविषये पश्यामः तेषां। बौद्धैः प्रत्यक्षानुमाने प्रमाणे स्वीकृते। तत्र कल्पनापूर्णम् अभ्रान्तं प्रत्यक्षम् इति न्यायबिन्दुकारः वदति। तत्र कल्पनापूर्णं नाम किम् इति चेत् कल्पनारहितं कल्पनापूर्णं भवति। बौद्धानां प्रत्यक्षं निर्विकल्पकं भवति। पदार्थानां क्षणभङ्गुरत्वात् इन्द्रियार्थसन्निकर्षक्षणे प्रथमे निर्विकल्पकप्रत्यक्षस्यैव सम्भवात्, द्वितीये तु पदार्थस्यैव नाशात् अप्रत्यक्षमेवेति पूर्ववस्तुनः स्वीक्रियते। अतः सविकल्पकं नाम प्रत्यक्षम् अप्रामाणिकम् अर्थात् भ्रान्तिकल्पनामात्रम् इति ते स्वीकुर्वन्ति। स्वार्थपरार्थभेदेन अनुमानं द्विविधं भवति। तत्र स्वार्थं नाम त्रिरूपात् लिङ्गात् अनुमेये ज्ञानं तदनुमानं, त्रिरूपलिङ्गाख्यानं परार्थानुमानम् इति न्यायबिन्दुकारः वदति। त्रिलिङ्गञ्च पक्षसत्व सपक्षसत्व विपक्षव्यावृत्तञ्च। तत्र योगाचारमतविषये पश्यामः।
महायान अनुयायी योगाचाराः भवन्ति। योगस्य प्राबल्येन एतैः आचरितत्वात् योगाचारः इति एतेषां नाम अभवत्। बाह्यवस्तुनः यथार्थज्ञानाय शून्यत्वज्ञानाय योगस्य आचारे विज्ञानवादिनः अतिष्ठन् योगाचारमतं विज्ञानवादिमतम् इत्यपि कथ्यते। इदं शून्यवादस्य प्रत्याख्यानाय प्रवृत्तम् इति वक्तुं शक्यते। शून्यवादिनः माध्यमिकाः शून्यमेव परमं तत्त्वं मन्वते, अतः सर्वं शून्यमिति ते वदन्ति। किन्तु विज्ञानवादिनः अत्र तद्वादं प्रतिक्षिपन्ति। तथा च येन चित्तेन विज्ञानेन जगतः मिथ्यात्वं ज्ञायते तत् चित्तं तु सत्यमेव मन्तव्यम्। अतः चित्तं बुद्धिमनविज्ञानरूपम् एकं सत्यं तदितरत् सर्वम् असत्यम्। अतः विज्ञानमात्रवादित्वात् योगाचाराणां विज्ञानवादित्व उपाधिः समागतः। योगाचारमतं मैत्रेयनाथेन प्रतिष्ठापितम्। एतत् प्रणीतग्रन्थाः तावत् बहवः अद्यत्वे नोपलभ्यन्ते, यथा महायानसूत्रालङ्कारः, धर्मधर्ता विभङ्गः, महायान उत्तरतन्त्रं, मध्यान्तविभङ्गः इत्यादयः। किन्तु अभिसमपालङ्कारिकानाम् एकः ग्रन्थः अष्टपरिच्छेदैः अद्यत्वेपि उपलभ्यते। एवमेव मैत्रेयनाथशिष्यः आर्यः असङ्गः बहुग्रन्थप्रणयनेन योगाचारमतं तावत् पोषितवान्। तत्र आचार्यवसबन्धोः शिष्यः स्थिरमतिः अपि बहून् ग्रन्थान् अरचयत्। योगाचारमते धर्मकीर्तेः स्थानम् अवश्यमेव सर्वैः अस्माभिः स्मरणीयं भवति। एते मीमांसाशास्त्रविदुषः कुमारिलभट्टस्य समकालिकाः भवन्ति। बौद्धन्यायमतस्य अयं पूर्णाधिकारी इति एतेषां ग्रन्थानाम् अध्ययनेन ज्ञायते। तत्र प्रमाणवार्तिकम् एवं न्यायबिन्दुः अस्य सुप्रसिद्धौ ग्रन्थौ आस्ताम्। अन्येपि ग्रन्थाः प्रमाणविनिश्चयादयः योगदानभाजः भवन्ति इति वक्तुं शक्यते। तत्र योगाचारस्य यः सिद्धान्तः तद्विषये पश्यामः। विज्ञानम् एकमात्रं परमं तत्त्वं, बाह्यवस्तुनः सत्ता मिथ्या, चित्तस्य सत्त्वं तु परमार्थं, चित्तस्यैव विज्ञानशब्दवाच्यत्वं, चित्तस्यापि सत्ता अस्वीकारे सर्वविचारभङ्गप्रसङ्गः स्यात् इत्येवमादयः एतेषां सिद्धान्तः भवति। चित्ततत्त्वविषये तावत् लङ्कावतारसूत्रे उच्यते, चित्तं वर्तते चित्तं चित्तमेव विमुच्यते, चित्तं हि जायते नान्यत् चित्तमेव निरुध्यते इति। चित्तमेव मनः विज्ञानञ्च। चेतनक्रियासम्बन्धित्वे सति चिदिति, मननक्रियासम्बन्धित्वे सति मन इति, विषयग्रहणकारणे तु विज्ञानमिति व्यवह्रियते। उक्तं च तत्रैव लङ्कारसूत्रे, चित्तम् आलय विज्ञानं मनो यन्मननात्मकं गृह्णाति विषयान् येन विज्ञानं हि तदुच्यते इति। परिदृश्यमानं जगत् विज्ञानस्यैव विकारः, अर्थात् विज्ञानात् अनन्यत् इत्यर्थः। विज्ञानस्य परिणाम एव जगत्। विज्ञानस्य बहुभेदघटकत्वेपि प्रवृत्तिविज्ञानम् आलयविज्ञानम् इति तस्य प्रधानभेदः तावत् उच्यते। तत्र प्रवृत्तिविज्ञानं नाम किम् इति चेत् उच्यते, क्रियाशीलचित्तं प्रवृत्तिविज्ञानम्। अत्र विषयिणः प्रतीतिः एव जायते। प्रवृत्तिविज्ञानम् आलयविज्ञानात् भवति, तत्रैव लीयते च। इदं विज्ञानं क्षणिकं परिवर्तनशीलं च भवति। बुद्धविदः प्रवृत्तिविज्ञानस्य सप्तभेदान् प्रतिपादयन्ति, यथा चक्षुर्विज्ञानं, श्रोत्रविज्ञानं, जिह्वाविज्ञानं, घ्राणविज्ञानं, कामविज्ञानं, मनोविज्ञानं, क्लिष्टमनोविज्ञानं चेति। तत्र आलयविज्ञानविषये पश्यामः। आलयं नाम स्थानम् इत्यर्थः। चित्तस्य स्थानं चित्तमेव वा अर्थः तस्य भवति। इदं क्लेशाद्युत्पादकधर्माणां बीजं स्थानं भवति। कालविशेषे क्लेशाकारतां जनयन्ति च। आलयविज्ञानेनैव समस्तवस्तुनः जगतः उत्पत्तिः, वैश्विकसमस्तधर्माः एतदाश्रिताश्च सन्ति। यथा समुद्रे वायुबलेन तरङ्गाः जायन्ते, नित्यं प्रभवन्ति च, तथैव आलयविज्ञानसमुद्रे विषयप्रभावेन सप्तप्रवृत्तिविज्ञानानि तरङ्गायन्ते। उक्तं च लङ्कावतारसूत्रे एव, तरङ्गा उदधेर्यत्वत् पवनप्रत्ययोरिताः नृत्यमानाः प्रवर्तन्ते व्युच्छेदश्च न विद्यते। आलयौघस्तथा नित्यं विषयपवनेरितः
चित्तैस्तरङ्गविज्ञानैः नृत्यमानः प्रवर्तते। आलयविज्ञानात् प्रवृत्तिविज्ञानस्य उत्पत्तिशक्तिः वासना कथ्यते। योगाचाराणाम् आलयविज्ञानम् आत्मपदार्थः इति वक्तुं शक्यते। अन्यत्र प्रायः चार्वाकव्यतिरिक्तदर्शनेषु आत्मा परिवर्तनशीलः भवति, किन्तु न तत्र आलयविज्ञानं ध्रुवं परिवर्तनशीलमेव भवति इति विशेषः। इदानीं तपस्विजीवनं सांसारिकजीवनम् उभयं विहाय मध्यमः कश्चन मार्गः माध्यमिकैः आदृतः, अत एव ते माध्यमिकाः कथ्यन्ते। शून्यस्यैव तत्त्वं वर्णयन्ति माध्यमिकाः, अतः बाह्य आभ्यन्तरयोः शून्यमेव, अत एव ते शून्यवादी इत्यपि कथ्यन्ते। माध्यमिककारिकायां तत्त्वसङ्ग्रहस्तु एवम् उक्तं वर्तते। न सन्नासन्न सदसन्न च आप्यनुभयात्मकं चतुष्कोटिविनिर्मुक्तं तत्त्वं माध्यमिकाः विदुः इति। न सत् नासत् न सदसत् न अनुभयात्मकम् इति चतुष्कोटिः। नागार्जुनस्तु प्रतीत्यसमुत्पादस्य परिणतत्वेन शून्यवादं प्रकाशयति। यदा माध्यमिकारिकायां वदति यः प्रतीत्यसमुत्पादः शून्यतां तं प्रचक्ष्महे सा प्रज्ञप्तिरूपाय प्रतिपत्सैव मध्यमा इति। तत्र बहवो आचार्याः ग्रन्थप्रणयनेन शून्यवादं समर्थितवन्तः। यथा नागार्जुनः, आर्यदेवः, स्थविरबुद्धिपालितः, चन्द्रकीर्तिप्रभृतयः आचार्याः भवन्ति। तत्र शून्यवादिविषयप्रकाशने तु नागार्जुनस्य स्थानं तावत् विशिष्टमेव भवति। शून्यवादस्य बुद्धसमये एव प्रचारितत्वेपि तस्याः सैद्धान्तिकं स्वरूपं तावत् नागार्जुनेन दत्तम् इति तस्य विशेषास्पदत्वम् अनुभवितुं शक्यते। माध्यमिककारिका, प्रज्ञापारमितशास्त्रं, शून्यसप्ततिः, युक्तिषष्टिकादयः अस्य विशेषरचनाः भवन्ति। एवमेव तत्त्वसङ्ग्रहप्रभृतयः अपि ग्रन्थाः अपि अस्य प्रसिद्धाः एव सन्ति। एवं माध्यमिकसिद्धान्तः कः इति विषये पश्यामः। तत्र माध्यमिकानां तावत् शून्यवादः, अद्वैतसिद्धान्तेन ईषत्साम्यं भजते। यथा तावत् अद्वैतिनः अविद्यायाः सदसदनिर्वचनीयत्वादिकं स्वीकुर्वन्ति, तथैव शून्यवादिनः अपि जगतः शून्यतां स्वीकुर्वन् तस्य चतुष्कोटिविनिर्मुक्तत्वं साधयन्ति। यथा ब्रह्मसत्यं तथा च अत्र शून्यं परमार्थं भवति। शून्यं वाचा तावत् विवरीतुं न शक्यते। अत्र प्रसिद्धवनितिः तावत् अस्तीति शाश्वतग्रहो नास्तीत्युच्छेददर्शनम् तस्माद् अस्तित्वनास्तित्वे नाश्रीयेद् विचक्षणः इति। माध्यमिकाः सत्यस्य संवृत्तिसत्यत्व परमार्थसत्यत्वभेदेन द्वैविध्यं स्वीकुर्वन्ति। संवृत्तिः अविद्या भवति, तयैव अविद्यया सर्वपदार्थाः अपि आवृताः भवन्ति। समन्तात् वर्णं संवृत्तिः भवति, सर्वं पदार्थजातं समन्तात् वर्णं करोति इत्ययं संवृत्तिसत्यं। संवृत्तिसत्यमपि सत्यमित्याभेदेन द्विविधं भवति। निर्दुष्टेन्द्रियग्राह्य घटपटादिविज्ञानं व्यावहारिकं सत्यसंवृत्तिः भवति। दुष्टेन्द्रियेभ्यो गृहीतं ज्ञानम् अर्थात् व्यवहारे मिथ्यावत् या भवति सा मिथ्यासंवृत्तिः भवति। एवं परमार्थसत्यं नाम किम् इति विषये पश्यामः। कालत्रयेष्वपि अबाध्यत्वेन शून्यं निर्वाणं च परमार्थसत्यं भवति। परमार्थसत्यं यद् भवति तद् मनोवाचाम् अगोचरं भवति। अतः उक्तं शून्यमिति न वक्तव्यम् अशून्यमिति वा भवेत्, उभयं नोभयं चेति प्रज्ञप्त्यर्थं तु कथ्यते। व्यवहारदशायामेव परमार्थसत्यम् उपदेष्टुं शक्यते। व्यवहारम् अनादृत्य परमार्थस्य उपदेशस्तु कर्तुं न शक्यते। उक्तं माध्यमिककारिकायां व्यवहारम् अनाश्रित्य परमार्थो न देश्यते, परमार्थमनागम्य निर्वाणं नाधिगम्यते इति। इदानीम् अधीतस्य पाठ्यांशस्य विषयसङ्ग्रहं पश्यामः। बुद्धस्य उपदेशानां तावत् व्यक्तिभेदेन प्रतिपत्रभेदेन सङ्कलितत्वेन महती विचारपरम्परा तावत् दृष्टिगोचरा भवति। एकस्य बुद्धस्य उपदेशस्य एव तदर्थनिर्णायकेषु मतिभेदप्रभेदाः अभवन्, किन्तु सर्वेपि बौद्धाः निर्वाणस्यैव पारमार्थ्यम् अङ्गीकुर्वन्ति इत्यत्र न विवादः। तस्य आत्मसात्करणायैव सर्वेपि यतन्ते। मार्गानाम् अनेकत्वेपि प्रायः गन्तव्यं सर्वेषाम् एकमेव यथा लोके भवति तद्वत् तथा च बुद्धिसामर्थ्यादिभेदेन
अयमर्थः प्रतिव्यक्तौ निर्वाणाप्तिभावान् जागरयन् एव वर्तते। जीवनस्य सुयोग्यकरणाय बौद्धमार्गाः, तदुपदेशाः, तदन्तर्वर्तिनः दार्शनिकतत्त्वानि च नूनमेव श्रद्धया अनुकरणीयाः अस्माभिः। तेन अनुकरणेन वयं सर्वेपि लाभान्विताः भवामः। सर्वोपि बौद्धस्य यः दार्शनिकपक्षः भवति स नूनमेव सर्वेषां प्राणिनां परमहितम् उपदिशति इत्यत्र न संशयलेशोऽपि। सर्वत्रापि आचारस्य विषये, सर्वस्यापि लोके कथं वर्तितव्यम् इत्यादि विषये तत्र महान् तावत् उपदेशक्रमः तत्र बौद्धसाहित्यादिषु अस्माभिः प्राप्यते। तथैव सर्वेपि ये बौद्धाः, चत्वारः अपि बौद्धाः, श्रौत्रान्तिकवैभाषिकयोगाचारमाध्यमिकाः सर्वेपि यत् जीवनस्य यत् परमं हितं भवति, जीवनस्य यत् परमं लक्ष्यं भवति, तस्य प्राप्तये ये मार्गाः भवन्ति तेषां मार्गाणाम् उपदेशने एव प्रवृत्ताः इत्यतः वयमपि तत्र अस्य अध्ययनमुखेन तेषां विषयाणां ज्ञानार्जनेन परमलाभान्विताः भवामः इति संकल्पयामः। अनेन मदीयं वाचम् उपसंहरामि। धन्यवादाः।